धवोमि गों सर्वदर्वद्वाचतिष्ठदशाङ्कुलम् पुरुष एवेद गों सर्वं जद्भूतं जज्जभाव्यं उदामृतदुहेधारो जदन्नेनातिरो हरि एतावान् महिमातो जायाश्च पूरुषः भूतानि त्रिपादशाव्रतां देवी पादु उदयत्पुरुषः पादु सेहा भवत्पुनः विराजनायत विराजो हरिपूरुषः सजातो अत्यरिजतपश्चात् भूमिमधो पुरः सर्वभूतः संवृतं बृहदाजं पशुशासने वायव्यानारण्या ग्राम्याश्च तस्मात् स्वा अजायन्त जे केशो वया दत्तः गावो तस्मात् स्मा जाता अजावयः सद्पुरुषां यदधूपतिधा विकल्पयन्नामुखं किमशासीत् किं बाहु किमोरोपादा उचेते चन्द्रमा मनसो जातचो अजायत स्वप्राद्वाय समुखाग्नि अजायत विघादेवा जगवतन्वता वसन्तोषासीदा च मेद्महाधरतविः जगेन जगमय जन्तदेवासानि धर्माणि प्रथमान्याजन् देहनाकं महिमानः ददन्त जतपूर्वे साध्यान्ति देवाः छोड़ दीजिए। नारायण भगवान की जय। पवित्रमदेव सविता पुनातो पवित्रेण सतधारेण यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ह्रीं क्लीं